लीलावती इति कश्चन ग्रन्थः श्रुतपूर्वः केन रचितः? भास्कराचार्येण अन्ये ग्रन्थाः रचिताः के ते? भास्कराचार्येण भास्कराचार्यः इति विशिष्टगणितज्ञः। तस्य जन्म अभवत् 900 वर्षेभ्यः प्राक् 1114 2014। तेन रचितेषु ग्रन्थेषु सुप्रसिद्धो ग्रन्थः लीलावती। यश्च ग्रन्थः बहुभिः उपयुज्यते गणितपरिज्ञानाय। बीजगणितमिति अपरो ग्रन्थः रचितः। सिद्धान्तज्योतिषमधिकृत्य गणितज्योतिषमधिकृत्य गणितभागम् अधिकृत्य रचितः ग्रन्थः सिद्धान्तशिरोमणिः। बीजगणितमिति ग्रन्थस्य विषयः अल्जेब्रा इति। एतत्तु विशिष्य अरिथमेटिक् जियोमेट्री। सिद्धान्तशिरोमणिः अस्ट्रोनमि, बीजगणितम् अल्जेब्रा इति विवेकः। इदानीं लीलावत्याः विषये मां भाषितुं केचन आहूतवन्तः। प्रायः गणितविषये तावत् सर्वत्र अस्माभिः भाषणं दीयते। अस्मिन् पर्याये चिन्तितं मया यत् अरिथमेटिक् किमुक्तम्? अरिथमेटिक् जियोमेट्री तत् किम् उच्यते? सिद्धान्तगणितं बीजगणितम् इति अल्जेब्रा। बीजगणितम् इत्यस्मिन् ग्रन्थे अल्जेब्रा अरिथमेटिक् इत्यस्य पाटीगणितम् इति क्षेत्रगणितं पाटीगणितं। क्षेत्रगणितं क्षेत्रे क्रियते जियोमेट्री। तत्र लीलावत्याः किं वैशिष्ट्यं वर्तते येन च अन्येषु ग्रन्थेषु सत्स्वपि अयं ग्रन्थः बहुभ्यः वत्सरेभ्यः आद्रियमाणो वर्तते इति विचिन्त्य एकं भाषणं दातव्यं मया चिन्तितम्। अतः तस्य शीर्षकमेवं दत्तं, ब्यूटिफुल् ब्लेंड ऑफ पोएट्री, अरिथमेटिक एंड जियोमेट्री। अग्रे युष्माभिः तत्र भास्कराचार्यविषये विबुधाभिवन्दितमनो जयतिश्री भास्कराचार्यः इति विबुधाभिवन्दितपदः। जयतिश्री भास्कराचार्यः। विबुधाभिवन्दित इत्यस्य द्विधा व्युत्पत्तिः भवति। विबुधशब्दस्य कोऽर्थः? पंडितः, ज्ञानी पंडितः। विबुधशब्दः देवतावाच्यः भवति। अमरकोशे वर्तते खलु। तद् विबुधाभिवन्दितपदः इति पदशब्दोऽपि व्यर्थकः भवति। तद् पदम् इति लोकेऽपि सुप्तिगन्तं तथा च विबुधाभिवन्दितपदः इत्यस्य विबुधैः पण्डितैः आराध्यमानं पदं यस्य इति एकः अर्थः। पंडिताः यं पूजयन्ति
इति एकः अर्थः। अपरश्च अर्थः अनेन यः रचितः ग्रन्थः सः तादृशो वर्तते यत् देवताः अपि विस्मयाविष्टाः। सरस्वती एव स्वयं विस्मयाविष्टा भूत्वा एवं भास्कराचार्यं प्रशंसति इत्यस्मिन् अर्थे विबुधापि वन्दितपदः जयति। तथा पदप्रयोगः अनेन क्रियते येन देवताः अपि विस्मयाविष्टा भूत्वा इति आराधयन्ति इत्यस्मिन् अर्थे विबुधापि वन्दितपदो जयति श्री भास्कराचार्यः इति केनचित् एवं लिखितमस्ति। पुरातनकाले तावत् सर्वे विषयाः शिल्पशास्त्रविषयो वा भवतु, गणितशास्त्रविषयो वा भवतु, सङ्गीतशास्त्रविषयो वा भवतु, यद्वा तद्वा भवतु, प्रायः ये सर्वे ग्रन्थाः पद्यरूपेण रचिताः आसन्। आर्यभटीयविदर्शनग्रन्थः वर्तते, सिद्धान्तस्वरूपिणी वा भवतु, लीलावती वा भवतु, बीजगणितं वा भवतु, पद्यात्मकेन रचिताः। तत् किमर्थं क्रियते? तत्र सौकर्यं वर्तते इति क्रियते अथवा लभ्यन्तराभावात् क्रियते? किं सौकर्यं? स्मरणसौकर्यं। स्मरणं, लालित्यं, संक्षेपेण कथनं, संक्षेपेण कथनं, लालित्यमपि भवति। पद्ये या रमणीयता भवति सा गद्येन भवति इति। अथ च प्रायः सर्वे ग्रन्थाः कण्ठस्थीकृताः। प्रधानत्वे एव यन्त्रादिकं नासीत्, पत्रादिकं नासीत्। अतः अयं सम्प्रदायः आसीत् यत् शिष्य-गुरुशिष्यपरम्परया कण्ठस्थाः ग्रन्थाः। अतः तत्रापि सौकर्यं लाघवं वर्तते इति कृत्वा पद्यात्मकः अयं ग्रन्थः। अग्रे अलङ्कारपरिचयः वर्तते। शब्दालङ्कारः, अर्थालङ्कारः इति द्विधा प्रायः। आङ्ग्लभाषायाम् मानसोरा इत्यादि उच्यते। शब्दार्थ उभयालङ्कारः अपि अस्ति, एवं बहुधा भवति, बहुधा भवति। सामान्यतः विभागः एतत् सर्वं प्रयच्छामि अहम्। अग्रे अग्रे अयं श्लोकः पठतु। लीला गलो लुल्लो कालो त्वया पठितं मिश्रा। लीला गलरु लल्लू लकाल व्याल विलासे गणेशाय नमो नील कमलामलकान्तये। अन्ते शब्दालङ्कारस्तु स्पष्टः। लकारः द्वारम् आवर्तते। कोऽर्थः? लीला गलरु लकाल व्याल विलासिनि गणेशाय नमो नील कमलामलकान्तये। गणेशाय नमः। कीदृशाय गणेशाय? नीलकमलामलकान्तये। अन्यच्च लीलागलकालविलासिनि इति एकं पदम्। व्यालशब्दः किं वाचकः भवति? व्याल इति
सरीसृपः सर्पवाची व्यालसरीसृपः इति पठितम् अमरकोशे। नीतिशतके किञ्चित् अधीतम् आदावे वर्तते व्यालं वालं नाळं इन्द्रस्वरूपं समुद्रं तते चेत्तं वज्रमिथिरीशतसमप्रान्ते माधुर्यं मधुबिन्दुनारचयिं क्षाराम्बुधेरीकते एतं वाञ्छति व्यर्थदान् वसति सतां सुखैः सुखास्यन्तिभिः। व्यासशब्दः प्रयुक्तः। व्यालं बालं नाळतन्तुभिः असौ ऊर्ध्वं समुद्रं गते। व्यालशब्दः सर्पवाची भवति। अथ च कुञ्जरवाचको भवति। कुञ्जरवाचको भवति। अत्र कालव्यालविलासिनी इति प्रयोगः। ब्लैक सर्पेंट कालव्याल सर्पेंट इत्युक्ते स्नेक कालव्यालविलासिनी गणेशः भवति वा सर्वभूषितः शिवः खलु भवति। तर्हि कथमेव गणेशाय इति स्पष्टमपि हितम्। जठरबन्धनार्थं सः कृष्णसत्त्वम् उपयुक्तवान् आसीत्। तादृशविलासः अस्ति अस्मिन् इति व्यालविलासिन् जातः। एवमेव गणेशः उपलभ्यते सर्पसम्बन्धः न भवति। यदि च भवति कदाचित् एवं तत्र वदामि इत्युक्ते नागयज्ञोपवीतिने इति क्वचित् एव वर्णनं दृश्यते। त्वमेव अथ च शुक्लाम्बरधरं शशिवर्णम् इति सर्वत्र नीलकमलामलकान्तये इत्यत्र शशिवर्णत्वेन वर्णितः कथं नीलकमलामलकान्तियुक्तो भवेत्। ग्रन्थारम्भेपि अयं श्लोकः विद्यते। विरोधः भासते खलु। विरोधः भासते वा? विरोधः नास्ति। Suppose I am describing you as a fat man. How is it possible? See. गणेशे सर्वं पश्यति शिवो पश्यति क्वचिदपि एवं न भवति।
एवम् आरोपं यः करोति सः एव पश्यति। अथ च पूर्वं किं वर्तते लीलाकललोलोल तत्र कः अर्थः एतत् सर्वं काव्यव्यालस्य विशेषं व्यालस्य विशेषं लुलति इत्युक्तौ क्रीडति क्रीडति लुण्ठति लुठति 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 लुल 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 लम्बते इत्यर्थः अनन्तरं लोल इति अन्यत् अन्यत् एवम् इति मां नूतनम् अन्यद् विद्यते लोल इति शब्दस्य लोलः इति बहुत्र प्रयोगः क्रियते कस्मिन् अर्थे क्रियते तत्र क्रीडा चञ्चलः इति लोलः तथा च सर्पस्य विषये एवं विशेषणत्रयं सर्पः एवं लम्बते एवम् आयाति अनन्तरम् एवं तिष्ठति अथ च एवमेवं करोति ऑइलिंग एंड बॉइल अतः एवं वर्णनं लीलया गले लम्बते चञ्चलश्च भवति यदा कालव्यालः तेन विलसति इति अर्थः वर्तते लीलाकललोलकालव्यालविलासिनी गणेशाय तत्र श्रमः भवति नमो नीलकमलामलकान्तये तत्र एवं दृष्ट्वा मम विचारः सञ्जातः कथं समर्थनं कर्तुं शक्यते व्याख्यानेष्वपि किमपि न लिखितमासीत् अनन्तरं मया चिन्तितम् अस्यैव वर्णनं क्रियते परन्तु तत्र एवम् इति पश्यामः गणेशः पितुः अङ्के उपविश्य तेन सर्पेण सह क्रीडति लीलाकललोल कालव्यालः यः तेन सह अयं क्रीडति कालव्यालविलासिने गणेशाय अनन्तरं नीलकमलामलकान्तित्वं कथं भवति आगतम् नीलकमलामल भास्कराचार्येण विरचित लीलावत्याः विषये केचन श्लोकाः रमणीयाः वर्तन्ते तत्र रमणीयतां प्रतिपादयितुम् इदानीं मया मङ्गलश्लोकः एवं वर्तते लीलाकललोलकालव्यालविलासिने गणेशाय नमो नीलकमलामलकान्तये कालव्याल सर्पेण्ट् कालव्यालविलासिने इति वर्णनं क्रियते कथं भवति इति मया पृच्छा कृता गणेशः स्वगले सर्पं न स्थापयति वस्तुतः तत्र अग्रे गमितुम् अग्रिमे चित्रे तत्र तद्गुणालङ्कारः काव्यलिङ्गालङ्कारस्य तद्गुणालङ्कारः ज्ञायते न ज्ञायते
तद्गुणस्वगुणत्यागात् अन्यतस्वगुणोदयः स्वप्नागारं नाभावतीकृते अथवश्यम् अत्र इदानीं पश्यतु अलङ्कारविषये बहुना गच्छामः अग्रे किं काव्यलिङ्गालङ्कारः स्यात्काव्यलिङ्गं वागर्थो नूतनार्थसमर्पकः सहितस्त्वं जितोऽसि मनुरकन्दर्पा मच्चित्ते स्थितिर्लोचनः स्यात् काव्यलिङ्गं काव्यलिङ्गो नाम अलङ्कारः तत्र भवति कुत्र यत्र नूतनार्थसमर्पकः भवति अयं शब्दः कश्चित् वदति हे मन्दकन्दर्पा त्वं मया जितोऽसि वै मच्चित्तेऽस्ति त्रिलोचनः So I have Shiva in my heart. So this actually makes us recall some other instance. The one who has turned Manmatha into ashes is inside me, and therefore winning over is nothing for me. Statement doesn't convey. Jitosi, ye Mandakandarpa, O dull-witted fellow, I have conquered you. Why? Because Shiva is residing in me. So the Shiva residing in me actually makes you infer one more thing. So that it is so easy for me because the one who turned you into actor is with me. So Bhutanartha Samarpaka. So whenever we find this prayogas, Kavibihi yatra evam prayogaha kriyate tasmat prayogat yadnipi spartataya nadi idam nathapi anyaha arthaha asmaya कार्यते इति अर्थालङ्कारः तद्वत् अत्र तत् नीलकमलामलकान्तये इत्यस्य वर्णनं तस्मात् अस्माभिः एतत् अवगन्तुं पार्यते यत् गणेशस्य मुखे अत्यन्तं बालः अतः तादृशपाल्पल्यं वर्तते येन च तत् सर्पगतः यः कालरूपः सः अत्र प्रतिबिम्बितो भवति अतः कान्तिः तादृशी कॉम्प्लेक्शन नीलवर्णरूपेण वर्तते इति एवं वर्णनं कविना कृतं. So the one who is playing with the serpent which is hanging and which is coiling and uncoiling on Shiva's neck gracefully, and the one who has blue complexion, I offer my solution unto him, that Ganesha. So though he does not have, apparently he does not have serpent, so there is a virodha. So Neela Kamalamala Kantaye Ganeshaya, so it is a very beautiful description of Ganesha. Leela Gala Lugallola Kalavyala Vilasini Ganeshaya Nubu Neela Kamalamala Kantaye iti arthaha. Agre लीलागललुगल्लोल इत्यस्य अर्थः भवद्भिः सम्पादितः लीलागललुगल्लोल लीलया गले तथा मह्यं न रोचते गलत् इति शब्दः लीला एव गलः इति लीलागलः लीलागल गलस्य लुगल्लोलः इति लीलागललुगल्लोलः लीला एव गलः इति यथा ईश्वरस्य गलः का अस्ति तस्य न किमपि स्वरूपं लीला माया एव तस्य गलः अस्ति नहीं तर्हि सर्वं माया तथा समासः न सम्भवति यत्र अस्माभिः स्वरसतया वर्णनं क्रियते तत्र मायारूपस्य आविष्कारः न करणीयः तर्हि इदानीं वस्तुतः विद्यमानस्य वर्णनं गलः एव नास्ति तर्हि कथं लीलात्मकं गले तर्हि लीलया गले इति न सम्भवति कुतः न भवति लीलया गले अत्र कथं तृतीया समासः एवं तत्र कविभिः वर्णितं निश्चेतव्यम् असाधुत्वं स्यात् जनयते इत्यत्र तद्वदेव अत्रापि किमपि अस्माभिः साधनीयम्
ये सर्वे व्याख्यातारः एवमेव लीलाकलविषये तावत् न वक्तुमिति परन्तु गणेशाय एवं वदति इति वर्णयन्ति तत् न सङ्गच्छति इति मया चिन्तितम् अतः कालरूपः व्यालः इति कालव्यालः कालसर्पः इति न कालः एव व्यालः कालव्यालः कालव्यालः इत्यस्मिन्नेव अर्थे नहीं कालरूपः इत्येव अर्थे कालः एव व्यालः इत्युक्तौ किम् कालरूपः व्यालः तस्य विलासः शीलं यस्य तथा सर्वत्र वर्णनीयमिति न निर्बन्धः एवं यथा अस्माभिः वर्णयितुं शक्यते तथा अस्माभिः तत्र समर्थनीयम् यतोहि तत्र विद्यमानस्य वर्णनं यथा एतद्रूपेण वा भवतु तद्रूपेण वा भवतु कथञ्चित् एवमेव साधनीयम् अनन्तरं चित्रयामः अग्रे प्रीतिं भक्तजनस्य यो जनयते विघ्नं विनिघ्नं स्मृतः तं वृन्दारकवृन्दवन्दितपदं नत्वा वृन्दाननम् वाणीं सद्गणितस्य लक्ष्मी चतुरप्रीतिप्रदां प्रस्फुटां मुञ्चिताक्षरबलामपदैः आलित्य लीलावती. So Leelavati is the name of the text. So this is the first verse. Aham Leelavati Vachmi Chatura Preeti Pradam Leelavati Vachmi. Preeti Bhakta Janasya Janayate iti rupam. Sadhurva Sadhurva. Sadhurva. जनयते जनयति इति जनयति इति प्रयोगः तत् चिन्त्यताम् अत्र विद्यमानस्वारस्यं अग्रे केचन अत्र पश्यतु एतत् वक्तव्यं मतङ्कारणम् इति प्रयोगः प्रीतिं भक्तजनस्य यो जनयते विघ्नं विनिघ्नं स्मृतः वृन्दारकशब्दः देववाचः वृन्दारकवृन्दवन्दितपदम् मतङ्गारणम् वृन्दारकवृन्दवन्दितपदं नत्वा मतङ्गारणं नत्वा अत्र परिकरानुकूलालङ्कारः इति परिकरालङ्कारः ज्ञायते वा? न स्मर्यते अलङ्कारपरिकरः साभिप्राये विशेष्ये साभिप्राये विशेष्ये तु भवेत् परिकरानुकूलः यथा चतुर्णां पुरुषार्थानां दातादेवश्चतुर्भुजः चतुर्भुजः इति पुनः प्रयोगः कृतः इत्युक्तौ चतुर्णां पुरुषार्थानां इति द्योतयति इति रूपेण तत्र द्योतयति अलङ्कारः तद्वत् अत्र मतङ्गारणम् इति प्रयोगः मतङ्गारणम् इत्यत्र मतम् इत्युक्तौ स्वच्छन्दम् इति Matam gacchati iti matangaha. So the elephant goes fast, it's like nobody can control. Okay? The elephant has this power. Even if you want to feed, you have to do all sorts of things for it to be fed. So it has its own way of functioning. Okay? So even if you study animal things, so it will be very, very difficult to predict the behavior of. So therefore it is called matanga. Matanga gacchati iti matanga.
स्वच्छन्दं धरति। प्रकृते कुतः सशब्दः प्रयुक्तः इति चिन्त्यमाने the poet comments us now. So he also needs to move as he likes. So the way he has to employ is something which has to be completely free for him. So Matanganam, see, let my head be also working in such a way that I will get words as I like. साभिप्राये विशेष्येतु भवेत् परिकरान्तरः अतः मतङ्गाननं तम् अहं नत्वा इदं करोमि कुतः मम मतङ्गानं. So let my head also function like this. It is a beautiful अलङ्कार. मतङ्गानं परिकरः अग्रे गच्छामः. So in any typical text, बहवः विषयाः प्रतिपादिताः भवन्ति गणितविषये. परिभाषाप्रकरणम् आदौ भवति, अनन्तरं संख्यास्थानानि ते स्वयं भवति. निरंशपरिकर्मा इति परितः क्रियते इति परिकर्मा. So all around we find the basic arithmetic operators are described as परिकर्मास. So that will be described with the fractions with this. Then the Shunya Parikarma. So the 8th operation with 0 is a very, very interesting thing. So 0 is a very, very bizarre number. So consider it as a number itself is a big problem. But even if you consider, anyway, that is also described in very interesting. Then the Vyastarithi, Ittasankhya Nirnaya, so linear equation, quadratic equation. They study some mathematics. Some ideas. Very good. Okay. त्रैराशिक व्यवहार, मिश्र व्यवहार, श्रेणी व्यवहार, क्षेत्र व्यवहार, आपतिथि व्यवहार, कुटक व्यवहार, उपसंहार. Okay. अग्रे गच्छामः. This is a very beautiful text. So right from the beginning, अति रमणीयता वर्तते पद्ये. बाले बालकुरङ्गलोलदेवी लीलावती प्रोत्सुताम् पञ्चते पठ बाले बालकुरङ्ग बाले बालकुरङ्गलोलदेवी लीलावती प्रोत्सुताम् पञ्चतेकमिता विवाहकरणा अन्ता भवेयुपति रूपस्थान विभाग खंड गुणने कल्यासी कल्याणी चिन्नाचेन स्वेन एकतेज अत्र किं पृच्छते इति ज्ञायते वा? बाले बालकुरङ्गनयने इति वर्णनं केवलं चमत्कारात्. The one who has a very beautiful eye, just like a young deer. बालकुरङ्गलोलनयने लीलावती प्रोत्सिताम्. पंचत्रिएकमिता दिवाकरगुण. कोर्का दिवाकर शब्दः दिवाकर गुणः नाम सूर्येण गृहीता. भूतसंख्या हौದು ಎನ್ನಕ್ಕೆ ತಿಳಿದ ಅದೇ more interesting problem. It's a very interesting problem. Yes, Trighnaः कथं वर्ण्यते इति. This is very complicated issue. Yes, Trighnaः यः इत्युक्तौ x. अस्माभिः ज्ञातव्यम्. त्रिघ्नः त्रिभिरन्वितः स्वचरणैः चरणाय बन्धो भक्तः सप्तभिः स्वत्रिंशेन विवर्जितः सप्तभिः भक्तः स्वत्रिंशेन विवर्जितः स्वगुणितः हीनः द्विपञ्चाशता हीनः तन्मूले
after this operation, what is this? And Deva, you do all this operation. Asya vyasta vidhi iti nama. You have to come back to the reverse. If you move forward, there will be a problem. You have to start with this. So dasha vidhi gurikaha. So you start with this. Then stop. So there is a forward operation, there is a reverse operation. Only when you do the reverse operation, you will quickly get. एवं तत्र अग्रे विलोमक्रियाम् इति तस्य नाम विलोमक्रिया एतत् युष्मभिः कर्तव्यम् ओके मदकमलराशि मिश्रा मलकमलराशि रंसपञ्चांशषष्टिः त्रिनयन करिसूर्या येन तुर्येण चार्या गुरुपदमथ षड्भिः विदितं शेषपत्नीः सकलकमलसंख्या क्षिप्रमाख्यातस्य अमलकमलराशि राशि समूहः अमलकमलराशि तो there is a pond तटाकः तत्र बहुनि कमलानि अमलकमलराशि so this fellow will pick it up okay kind of lots of lotuses then त्र्यंश पंचांश षट्ठैः त्रिनयन हरिसूर्याः. So 1/3 of that lotus, 1/5 of that, and 1/6 of that he offered. So he offered 1/3 to Shiva, 1/5 to Hari, and 1/6 to Surya. Then yena turyena cha arya. Arya is to Amba. Yena turyena cha arya. Rasaartham eva. 1/4 of it he offered to Amba. Then Gurupada Mata Shradhi. Then he had some 6. Then he offered to Gurupada. Pujitam. Sheshapatnihi Sakala Kamala Sankyam Vikramatyahi Dasgala. So what is the total number of lotus this fellow plucked? एतत्तु अहं स्मरामि यदा अहं बालकः आसम् कश्चित् आगत्य कश्चित् पण्डितः आगत्य एतादृश प्रश्नान् पृच्छति. Sometimes they were able to solve, sometimes they were not able to solve. I felt very bad. So basically, he has been giving this kind of interesting verses from Leelavati. Now I know. So संस्कृत पंडित आगत्य एवं पृच्छति एवं कृतम् संपूर्ण कमल संख्या मदा इति कथयति. Basically some algebra, but it is put in a very nice, beautiful fashion. So यत्र अस्माभिः लोके विद्यमानान् उदाहरणान् गृहीत्वा एवं कथयति. त्रिनयन हरिसूर्या येन तुर्येण चार्या गुरुपदं सरति कृष्णं चेति सकल कमल संख्याम् क्षिप्रमाख्याहि. So then you have to do something like this, then you get the number of lotuses is 120. Ate एतत् स्वीकरोति एतत् उद्युक्तम् एतत् अस्य भागः त्रिंशः पञ्चमः षडंशः तुर्यांशः एतत् एवं भवति. अनन्तरं किम् उक्तम् गुरुपदम् अतः षड्भिः शेषपत्नीः षड्भिः अतः गुरुपदं पूजितम् इति किं ज्ञायते. एतत् शेषम् इत्युक्तौ पूर्णं यत् तस्मात् शेषम् x minus ज्ञायते. शेषं षड् तस्मात् किमायाति x 1 ज्ञायते. एवं रमणीयानि उदाहरणानि. सूर्य इति पदेन किं सूचितं? नहीं तेन अत्र अस्मि अर्थं शब्दैः सूर्याः सूचिताः
Shrestha. Surya is 1/6. He got 1/6. He offered 1/6 to Surya. अत्र अस्मिन् श्लोके पूजितम् इति अस्ति। गणितभागिनं पृच्छामि, पूजितम् इति शब्दः कुत्र अन्वयति? गुरुपदमधिषद्भिः पूजितम्, किन्तु अन्ये गुरुपदं पूजितम्, किन्तु इतरत्रापि तत्र एते सर्वे पूजिताः इति पूजितम् इति अन्यत्र पूजिता यत्र यत्र यथा भवति तथा तथा स्वीकारः। This is another very interesting. पंचांशो निकुलात् सतं मम गमत् यंशं श्रीं तयोः विश्वेशत्रिगुणोऽङ्गाक्षिप्तः गोलायमानो परः कान्ते एतकमालती परिमलप्राप्तैककालप्रिया रूपाभूतैतस्ततो नमुच्ये गृहे संख्यां वदा। Ali hi इत्युक्तौ भ्रमरः, विरेफः भ्रमरः। Ali संख्यां वद इति प्रश्नः। इदानीं वर्णयति। It is very interesting discussion. किं कथयति? ततः भ्रमरः गच्छति। पञ्चांशः पञ्चांशः अलिकुलात्। अलिकुलात् इत्युक्तौ एवं बीहैव्। ततः पञ्चांशः अन्यत्र गतः। कुत्र गतः? कदम्बम् अगमत्। कदम्बवृक्षं प्रति अगच्छत्। त्र्यंशं शिलीन्ध्रम्। शिलीन्ध्र इति अन्यः वृक्षः। 1/3 शिलीन्ध्रम् अगमत्। तयोः विश्लेषः। विश्लेषः इत्युक्तौ डिफरेन्स्। तयोः विश्लेषो नाम पूर्वं यद् उक्तं पञ्चांशस्य त्र्यंशस्य च यः विश्लेषः 1/3 - 1/5 इति विश्लेषः त्रिगुणः मल्टिप्लैड् बै 3 मृगाक्षी इति तत्र पुरतः विद्यमानां बालिकां कथयति वर्णयति। मृगाक्षी कुटजम् आगमत्। कुटज is another tree. Okay. Then he says Dolayamano Paraha, only one bee. This fellow started going. Okay. This fellow went. Then on the way, Etaka Malati Parimala Praptaika Kalam Priya Bhutain. See, this fellow went. So there is one fragrance from this side, one fragrance from other side. So this fellow did not know where to go. Dolayamano Paraha. Shall I go here? Many times we get problem. What should I do? Do I do this? Do I do this? So that is the kind of varnana. Okay, beautiful. Etaka malati parimala praptai ekakale. At the same time, you want to enjoy both this. Okay, so how can it happen? So therefore, dolayamana is oscillating. Itastato pramati he akashe. Ali Sankyam Vada. Tell me what is the total number of bees? There is Alankara here is Swabhavakti as well as what they call Upreksha. Okay? Swabhavakti is natural things are stated in such a beautiful way. In fact, a very beautiful example is there. I think next day I will have the example. Hey, this is the problem. This bee will not know whether it should go or it should go there. Next. Swabhav Yasokal Yashavat Vastuvarnanam. Udaharanam. Nice shloka. Ratnasthale Anjalaskumaraha Sankrantamakniyamkarindam Adakamastakalaphakeda Durodadhatri Vadanam Vilokya. Another one.
Ratnasthale Janujala Kumara. The boy just goes like Krishna's Varnam. The floor is Ratnasthal. Okay? Ratnasthale Janujala Kumara Sankrantam Atmiya Mukaravindam. So his own face, he just sees this. So he wants to get that. Okay? Adatu Gavaha. But he did not get it. Because Allah started crying. Guru Vidyamanasya Vadanam Parantu. Beauty is there. So this is called Svabhava. Okay, so the other one will leave. There are more interesting powers. Skip this. Do you know quadratic equation? Ax square plus bx plus c. How to find x? Sorry? No, minus b plus r minus root of b square minus 4ac. No, we have to memorize this, okay? As school boys, there is no way that we can skip this. Not very interesting. So there is an equation like this. A, B, X, so find X. So standard solution. See, this says something which has been usually stated in the form of Loka. Gunakrana. Atra Gandhashastre Gunashabrasya multiplication is Samanikaha Artha. Sometimes it also refers to sign. Gunakrana Murora Yudasya Rashehe. Rashi is C. Okay, numbers. Vitasya Yudasya Mathavya Gunakrana Devukam Vinam Rahitatam This is way. This you have to do. There is no way. So not now. Partha Karnavadhaya Marganaganam Udho Rane Sandate Atha Avataha Karnavadhaya Uthaha Jataha Marganaganam. Marganam nama Bana. Bana. See, Marganam. Marganaganam Udho Rane Sandate Tasyarthena Nivarya Tacharaganam. Tacharaganam itto Karnena Vayuktasya Nivaryanam Kritam. Tacharaganam Bhulaishyaruddhir Hayanin Shayaha Ashwaha. So, atra kiam karoti tatra tasya ashwan Bhulaishyaruddhir Hayanin Shalyam Shattihi. So that will also has to be tackled. Shalya, Sarathi. So, Shattihi with 6 arrows. Atha Yishudhisthitihi Avi Svitihi Yishudhihi Kiam karoti Chhatram Vajam Garvukam. Okay? Chichela Ish. Snap them off. Chhatram Vajam Garvukam. Kotha Chhatram Ala. See, this is what it is. So this is what is Chhatram. Upari Praya Vajam Garvukam. Dhanu. So he just shot them. Okay. So 3 arrows, 1 arrow for the flag, 1 arrow for the umbrella, another arrow for the bow. All gone. Then 1 arrow, Chichedasya Shiraha Sharena Ekena iti artha. Kati Te Arjuna Sandate. How many arrows did totally Arjuna shoot? Guru. Huh? 4.
21. 21. How did you चतुर्थी सवाई के हयात लक्षण go? Moola is Chaturthi. Moola to square root. मूल is चतुर्थी 4 times root x. X in the secret market. 4 times root x. 4 root x. Moola is Chaturthi. Ayane Shalyam Krati. Go to the next slide. Maybe I can answer. Half plus 4 root x. Karnavata Prasyarthena Nivarya Anantara Moola is Chaturthi. Ayane Nivarya. Then Shalyam Krati. Atha Ishudhisthiti. Chaturanga Samkarmukam. Chedasya Shiraha. Okay, so that is equal to x, total x. This is Sampurnam. Asya Vinyogaha evam jataha. Then x ki vidi vaktaya. Evam kriyate. Ched, nani, ayati, x is equal to 100, not 20%. Okay, so this is basically a quadratic equation. And there are two solutions. Negatives. Negative is not acceptable. Yate Shatam Agre. Another interesting part. Honeybee. Ramara. Alikula Dalam Malati Yadam Alikula Dalam Malati Yadam. So they went to Malati. Nikhil Navama Bhagaha Shadini Bringamekam Ishi Paripala Duklam. So it went into lotus. Then the lotus closed. You understand? It cannot come out. So the problem is the friend who was outside was making noise. Was making noise. That is what is Varnana. Nishi, Ratau, Parimaladuktam, Bhakamadhye, Nirutmam. Prati Ranati Ranantam. Ranantam Antaha Sitva, Shaka Pyoti. Tasya, Matini Itiva Svikriva. Akama Pati Itiva Pati. Pati Prati Ranati. What is the total number of pieces? See, now there is a big problem. Teaching mathematics, you just give some abstract equation. Find x, a, b, c. So real. So real examples, and it is so exciting. See, when you want to make mathematical education interesting, then you have to find lively examples like this. See, that is what I want to convey. Charm in conveying mathematics. A very lively example. So we should solve the following equations. Nothing. See here, same quadratic equation, all are quadratic problems. See, you relate to Purana, you relate to something which you find in nature, and still you convey the essence of quadratic equation and solve it. I think that in the small book, Nature of the Physical World, this says symbolic knowledge and intimate knowledge. He says, an elephant was sliding down a hill. Immediately say to the inclined plane, angle 30 degrees. The elephant is replaced by one dot and one mg, and then the whole hill is replaced by inclined plane. The whole charm is lost. Then, so one fellow got into this lotus, okay, the other fellow is sitting outside. Next. I think this is all we will conclude now. So this is another example, this is very lively. So these are all some equations like this, okay, how to sum the sum. So 1 plus 2 plus 3. Now what is 1 plus 2 plus 3 plus?
So that is n into n plus 1 by 2. Okay. If you simply sum 1 plus 1 plus 1 plus 1 n times, so it is totally n, right? N times 1 is n. So then you say 1 plus 2 plus 3 plus 3 and so on up to n. That will be n into n plus 1 by 2. Then if you make sum of sums, so this is basically, this can be itself considered as sum of sum. You understand? This is simple sum. 1 to n. Every element is 1. Now this can be considered as 1 plus 1. So that is 2. 1 plus 1 plus 1 is 3. Okay? So this can be considered as sum of sums. And the next level, sum of sum you can go on. Okay? Now, this is a very interesting application. Amazing. Now read this verse. Prativarsham gauhu sute. Every year the cow gives birth to a calf. Prativarsham gauhu sute. Varshakritayena karnaki tasyaha. Tasyaha karnaki, the cow. After 3 years, it starts giving birth. Understand? Every year a cow gives birth. After 3 years, the calf also starts giving birth. Then he says, Vidvanne Vipsati Varshaihi Gaurekasyascha Santatim Kataya. These are 20 years. Assume that the cow, none of the cow dies. All of them are alive. All of them are female source. All of them are female. Correct. All of them are female. Okay? Varshakritaye, Vimshati Varshaihi. This is basically the application of this, sum of sums. Any guess? What will be the order of the answer? I went to this cow shed today. They are saying secretly we will sell this. Okay, otherwise you cannot keep breeding. You keep on multiplying. You cannot hold them. So you can actually plan, assuming that I can sell one cow for 40,000 rupees. So what would be the money that I will make? What will be roughly? You guess something. Difficult. Is small number, large number? Small number. How small? Less than 100? Less than 100? In fact, it is a very large number. Some 1,728 or something. Okay? So if it keeps multiplying just like this, the answer will be, I don't have an answer, but I have some other slide. This is a very interesting problem which involves the sum of sums. Okay? Proceed. See, this is another problem. This is sum of we will do this. Suppose you have a triangle. See? Yadi samapuyvedu vitripani pramana ganaka padanavega ekadeshe sapadana govi gramamika hasteshu hasteshu evaratnam kadagram kate kanishu mulat mulat putra saha padati. Okay, this is basically a right angle triangle problem. Understand? A square plus b square, c square. See, this is a very interesting practical example. Again. Shunya alpha I will. Okay. Ananta is infinity. You know infinity? Infinity. What is infinity? Is it a number or not number? How when will it get infinity?
Pi's value goes to the number of Yes. because No, it's a concept. Concept. It's a concept. division by zero. The number of calculating will go to divide the number by zero. No. 5 divided by 2 kim Something. by 5 8 divided by 2 होता है 4 8 divided by 0.2 40. 40 0.2 इसको अगर करो 8 divided by 0.02 400 हेलो हाँ 8 divided by 0.0002 अत्र ग्राम भवति अच्छा यदा अधो विद्यमान राशिः न्यूनतां यति तदा फलं तु बृहत् भवति खलु भवतु तत्र बृहत् भवति इदानीं यदि 0 इति भवति अधो विद्यमान राशिः न्यूनतां यति इत्युक्ते अत्यल्पतां यदा तदा फलं तु अत्यन्तं बृहत् भवति यदा अधो विद्यमान राशिः 0 भवति तदा अनन्तो भवति there is no limit here it just blows out that is why I said 0 is something which is very bizarre okay the moment you approach it will simply blow out अच्छा think of any number multiply 2 into 4 4 into 8 4 into 1 4 इत्येवं रूपेण भवति okay multiply any number by any number either this number grows or this number reduces the moment you multiply with 0 whatever be the number it will collapse into 0 8 into 0 is 0, 4 into 0 is 0. so anything it will bring back to the dot in the line you understand 0 मध्ये भवति यद्वा तद्वा भवतु अत्र आयाति अनेन विभजने कृतमाने इतः प्रक्षिपति क्वचित् अनन्ते so it is a very bizarre number okay anyway इदानीं तत्र 0 इत्यस्य इदानीं यतः सर्वे वेदान्तशास्त्रेण परिचिताः अतः कथयामि इन्फिनिटी इत्यस्य वर्णनं क्रियते कथम् अस्माभिः ज्ञातुं शक्यते इट्स् वेरी डिफिकल्ट टु इमेजिन् so how do you explain infinity so अस्मिन् विकारः पूर्वमिदं sometimes you can use but it is similar to that पश्चात् अस्मिन् विकारः खहरे न राशौ खहर is the name that is used खम इत्युक्तौ आकारः तत् शून्यवाचकम् its base is 0 खम means 0 खहरः means खः हरः यस्य understand खम हरः आकाशं हरः यस्य इत्युक्तौ any number divided by 0 you understand the quantity obtained by dividing by 0 इत्यर्थः खहरे राशौ राशि is some number the rashi that you have obtained by dividing by 0 अस्मिन् राशौ विकारो न there is no change Rashi is quotient. number राशिः इत्युक्ते समूहः इत्यर्थः नंबर इत्यस्य राशि शब्देन प्रयोगः अस्मिन् खहरे राशौ न विकारः नो चेंज तदा अपि प्रविष्टेषु अपि निसृतेषु so you add any number to that you remove any number from that infinity remains unchanged Even if you remove infinity also it will be see पूर्णस्य पूर्णमादाय तदेव मया उक्तम् how he explains अस्मिन् विकारः खहरे न राशौ खहरे राशौ अस्मिन् विकारः न भवति कदा विकारो न भवति सामान्यतः प्रविष्टेषु विकारः भवति विसृतेषु विकारः भवति परन्तु खहरे राशौ ईदृशः विकारः न भवति कथम्
विश्वमि स्यात् लय सृष्टिकाले अनन्ते अच्युते भूतगणेषु यद्वत् अनन्ते अच्युते तत्त्वादग्निः सो लय सृष्टिकाले निस्सरन्ति लयकाले प्रविशन्ति इदानीं यद्वा तद्वा भवतु सः निर्विकारः इति यथा अस्माभिः अन्येषु शास्त्रेषु अवगम्यते तद्वत् अत्र अवगन्तव्यम् इति अति रमणीयतया तत्त्वं प्रतिपादयति अतः धन्यवादः सुंदरतया स्वप्रयासं प्राप्तवान् प्रकाशितवान् अस्ति अद्वैतवेदान्तविषये अपि उक्तं तेन यत् सायं यत् प्रतिपादितं गणितविषये तदर्थमपि वयं सर्वे कृतज्ञाः स्मः विश्वविद्यालयपक्षतः गणितविषये अलङ्कारविषये अपि सर्वतो व्याप्य आसीत् तस्य प्रतिपादनं च विश्वविद्यालये सर्वत्र स्वतन्त्र पुनः सः कदापि अत्र आगच्छतु इत्येव अहम् उक्त्वा विरमामि। वस्तुतः मया धन्यवादाः समर्पणीयाः यतोहि अहं कथयामि इममेव विषयं स्वीकृत्य कदाचित् बनारस् हिन्दू यूनिवर्सिटि गतवान् इत्युक्तौ अयं विषयः न प्रातः प्रतिपादितः विषयः इदानीं रिफ्रेशर् कोर्स् भवति खलु ये भवन्ति रिफ्रेशर् कोर्स् इति UGC BHU तत्र BHU मध्ये रिफ्रेशर् कोर्स् आसीत् तदर्थं भाषणं ददातु इति मां कश्चन अभ्यर्थितवान् मया कथः संस्कृतविषये एवं रिफ्रेशर् कोर्स् सर्वेषु विषयेषु भवति See, nowadays you don't get promotion without going to refresher course. So you have to do refresher courses. So every 6 years, so you have to refresh your ideas. So it will be not for 1 day, 3 weeks, long refresher course. All people go. Even Mani Shastri has to go and listen to all people. गतमासे आसीत् इतः अपि केचन शिक्षकाः गताः आसन् विद्यामन्दिरे भवति तदा मया गतम् अहम् एवं विषयं प्रतिपादितवान् तत्र प्रातः यत् प्रतिपादितं तं विषयमपि केचन तत्र पृष्ठतः भाषणं कृतवन्तः एकवारं मया एव दृष्टं तूष्णीम् अभवत् पुनः द्वितीयवारमपि आरब्धवन्तः तदानीमपि दृष्टं त्यक्तं तृतीयवारं पुनः भाषणं तत्र पृष्ठतः ये उपविशन्ति येषां तत्र रुचिः नास्ति ते भाषणं कृतवन्तः तदानीं मया एते शिक्षणीयाः इति कृत्वा 5 निमेषपर्यन्तम् अहं संस्कृते एव निन्दितवान् वयं सर्वे संस्कृतज्ञाः इति कथयन्ति संस्कृतिः इति कथयन्ति एवं संस्कृतिः इदानीं भवता इदानीं प्रकाश्यते इदानीं भवदर्थम् अयं विषयः कल्पितः नियमः कल्पितः वर्तते अतः वयं सर्वे बहु दूरात् तत्र आगत्य इदानीं तत्र भाषणं कुर्मः किमर्थम् एतत् कल्पितं यदि नेष्यते तर्हि बहिः गन्तव्यम् यदि निर्बन्धवशात् स्थातव्यं करोति तर्हि स्थित्वा अस्माभिः यावत् अवगमः भवति तथा प्रयत्नः विधेयः नो चेत् तूष्णीं वा स्थातव्यम् इति महता क्रोधेन मया अस्मत् अभिप्रायः व्यक्तिकृतः सः आगत्य तत्र क्षमां याते इति उक्तवन्तः अन्येपि उक्तवन्तः अहम् एतदर्थं कथयामि अत्र प्रतिपादने तावत् तत्र मम महती सन्तुष्टिः अभवत् ये विषयग्राहिणो भवन्ति तेभ्यः कथनेन महान् सन्तोषः भवति येषां वस्तुतः जिज्ञासा वर्तते इति अतः मया धन्यवादाः समर्पणीयाः कवित्वनिवेदनं शिरसि मालिक रसिकेषु रसस्य निवेदनं कवित्वनिवेदनम् अरसिकेषु कवित्वनिवेदनं शिरसि मालिक यद्वा तद्वा क्रियताम् एतत् मा करोतु
भविष्यसि मालिक चतुरानन मम यत्किमपि मदीयं कर्मफलं प्रयच्छामि परन्तु एतादृशस्थितिः मह्यं मास्तु आर्थिकेषु कवित्वनिवेदनं यथेच्छं त्वं लिख चतुरानन मम श्रमः नास्ति परन्तु एतत् वरं मा लिख ॐ सर्वे भूतो सन्तु सर्वे पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु